हरि बोल, हरि हरि बोल, हरि हरि बोल। तन्तो योगिनश्चैव पश्यन्तात्मानवस्थितौ जज्ञो प्राकृतात्मानो नैव पश्यन्ति चेतसः। यदादित्वं गतं तेजो जगदभासयतेऽखिल यच्छन्द्रामसि यच्चाग्नौ तत्तेजो विद्धि मामगौ। यावा विश्वज भूतानि धारयामहमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विध सर्वश्च चाहं हृदि सन्निविष्ट मतस्मृतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेद विवेद चाह द्वावैमो पुरुषो।